नमस्ते, मम नाम मुनिश्री प्रियदर्शिनी। अहम् अद्य पञ्चतन्त्रस्य मित्रसम्प्राप्तेः तन्त्रे विद्यमानं वृषभवृषणानुसारि शृगालकथां कथयामि। कथायाः परिचयश्लोकः एवम् अस्ति। शिथिलौ च सुवृद्धौ च पततः पततः न वा निरीक्षितौ मया भद्रे 10 वर्षाणि 5 च। कस्मिंश्चित् अधिष्ठाने तीक्ष्णविषाणः नाम महावृषभः वसति स्म। स च मदातिरेकात् निजयुद्धं परित्यज्य शृङ्गाभ्यां नदीतटानि विदारयन् मरकतसदृशानि सस्यानि भक्षयन् अरण्यवासी अभवत्। तत्र अरण्ये प्रलभक नाम शृगालः वसति स्म। स कदाचित् पत्न्या सह नदीतीरे उपविष्टः आसीत्। तीक्ष्णविषाणः जलार्थं तदेव तटमागतः। तस्य लम्बमानौ वृषणौ दृष्ट्वा शृगाली पतिम् अवदत्, स्वामिन् पश्य, अस्य वृषभस्य लम्बमानौ मांसपिण्डौ तौ एकेन क्षणेन एकेन प्रहारेण वा पतिष्यतः इव दृश्यते। अतः भवान् अस्य अनुसरणं करोतु। शृगालः अवदत्, प्रिये, न ज्ञायते कदाचित् अतयः पतनं भविष्यति वा न वा, तत् किं वृथा श्रमाय मां नियोजयसि। अत्रैव जलार्थम् आगतान् मूषकान् भक्षयिष्यामि। त्वया सह यदि वृषभस्य पृष्ठे गमिष्यामि तदा कश्चिदेतत् स्थानं समाश्रयिष्यति। शृगाल्याः, भो कापुरुषस्त्वं, यत् किञ्चित् प्राप्तं तनेव सन्तोषं करोषि। अपरं मूषकमांसस्य निर्विण्णाहम् एतौ मांसपिण्डौ पतनप्राय दृश्यते। तत् सर्वथा नान्यथा कर्तव्यं। तदा कर्ण्य शृगालः स्वस्थानं परित्यज्य तीक्ष्णविषाणस्य पृष्ठमन्वगच्छत्। एवं सः तस्य पृष्ठतः सभार्यः परिभ्रमन् चिरकालमनयत्। न वृषणयः पतनमभूत्। एवं यदा 15 वर्षाणि अतीतानि तदा शृगालः स्वभार्यामाह, शिथिलौ च सुवृद्धौ च पततः पततः न वा निरीक्षितौ मया भद्रे 10 वर्षाणि 5 च। धन्यवाद।